एकदन्तं महाकायं रक्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुविलसन्मौलिं वन्देऽहं गणनायकम् अम्बिका हृदयानन्दं मातृभिः परिपालितं भक्तप्रियं मदोन्मत्तं वन्देऽहं गणनायकं चित्ररत्नविचित्राङ्गं चित्रमाला विभूषितं कामरूपधरं देवं वन्देऽहं गणनायकं गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकं मूषकोत्तमम् आरुह्य देवासुरमहाहवे योधुकामं महावीर्यं वन्देऽहं गणनायकं यक्षकिन्नरगन्धर्व सिद्धविद्याधरैः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं गणाष्टकम् इदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत्।